पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं जग्रामत् शासनानशने बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविकोसमुद्रे तं विश्वशम्भुवम् पद्मकोशप्रतीकाशको हृदयं चाप्यथोमुखम् अथो निष्ट्यार्चर्विश्वतो मुखः परचसि पृथिव्या विष्णो देवत्वम् परमस्य वित्से विचक्रमे पृथिवीपदम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः पद्मे स्थितां पद्मवर्णां तामिहो बह्वये श्रियम् चन्द्रादानां तामिहो बह्वये श्रियम् मनसः कामवागूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्यमपमञ्जुना यतवर्ग्या सुकल्पमग्ने दत्तव प्रवर्तन्ते नारायणे प्रलीयन्ते ॐ अथ नित्यो नारायणः ब्रह्मा नारायणः ततो मृतत्वमश्नुत इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकयाभारात् वन्नाः त्वं हिमन्